एवमुक्त्वा महात्मानो वानरावारणोपमा उद्भेदूर्गगनं शीघ्रं गरुडानिलशीघ्रः जाम्बवांश्च शुषेणश्च वेगदर्शी च वानरा ऋषभश्चैव कलसान् जलपूर्णा दनायन् नदीसदानां पञ्चानां जलं कुम्भेषु चाहरन् पूर्वात् समुद्रात् कलशं जलपूर्णमदानयत् सुषेण सत्त्वसम्पन्न सर्वरत्नविभूषितं वृषभो दक्षिणादूर्णं समुद्र राजल्यमाहरत् रक्तसन्दनशाखाभिः संवृतं काञ्चनं घटं कवयः पश्चिमाद्योऽयम् आजहार महानवाद् रत्नकुम्भेन महता सीतं मारुतविक्रम उत्तराच्च जलं शीघ्रं गरुडानिलविक्रम आजहार च धर्मात्मा नलसर्पगुणान्वित ददस्तैर्वानरैश्चेत् आनीदं रक्षय तज्जलम् अभिषेकाय रामस्य शत्रुघ्न सचिवैः सह पुरोहिताय श्रेष्ठाय सुरभयश्च निवेदयत् तथा स प्रयतो भर्तो वसिष्ठो ब्राह्मणैः सह रामं रत्नमये पीठे स हि सीतं न्यवेशयत् वसिष्ठो वामदेवश्च जापरालितकाश्यप कात्यायन सुयज्ञश्च गौतमो विजयस्तथा